अथ षोडशोऽध्यायः दैवासुरसंपद विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शोच मद्रोहो नातिमानिता भवन्ति संपदं दैवी मभिजातस्य भारत दम्बो दर्पो भिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ संपदमासुरी दैवी संपद विमोक्षाय निबंधायासुरी मता माशूचः संपदं दैवी मभिजातोऽसि पांडव द्वौ भूतसर्गो लोकेस्मिन् दैवयासुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थमिश्रिणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनिश्वरम् अपरस्परसंभूतं किमन्यत् कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्योग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदन्विताः मोहाद्गृहीत्वा सद्ग्राहन् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयं च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतिर्वद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थ मन्यायेनार्थसञ्चयान् इदमद्य मया लब्ध मिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमवृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसंभावितः स्तब्धा धनमानमदन्विताः यजन्ति नाम यज्ञैस्ते
दम्भेना विधिपूर्वकं अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मा परदेहेषु प्रद्विष्वन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभा नासुरीष्वेव योनिषु आसुरीं यो निमापन्ना मुडा जन्मनि जन्मनि मामप्राप्येव कौन्तेय ततो यान्त्यधमाङ्गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमुद्वारैस्तिविर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परं गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसंपदविभागयोगो नाम षोडशोऽध्यायः ॐ श्रीकृष्णाय अर्पणमस्तु।